नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। ॐ श्री कृष्णाय नमः। ॐ कमलानाथाय नमः। ॐ वासुदेवाय नमः। ॐ सनातनाय नमः। ॐ वसुदेवात्मजाय नमः। ॐ पुण्याय नमः। ॐ लीलामानुषविग्रहाय नमः। ॐ श्रीवत्सकौस्तुभधराय नमः। ॐ यशोदावत्सलाय नमः। ॐ हरये नमः। ॐ चतुर्भुजात्तचक्रासि गदाशङ्काध्यायुधाय नमः। ॐ देवकीनन्दनाय नमः। ॐ श्रीशाय नमः। ॐ नन्दगोपप्रियात्मजाय नमः। ॐ यमुनावेगसंहारिणे नमः। ॐ बलभद्रप्रियानुजाय नमः। ॐ पूतनाजीवितापहाराय नमः। ॐ शकटासुरभञ्जनाय नमः। ॐ नन्दव्रजनानन्दिने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ नवनीतविलिप्ताङ्गाय नमः। ॐ नवनीतवराय नमः। ॐ अनघाय नमः। ॐ नवनीतनवहारिणे नमः। ॐ मुचुकुन्दप्रसादकाय नमः। ॐ षोडशस्त्रीसहस्रेशाय नमः। ॐ त्रिभङ्गिने नमः। ॐ मधुराकृतये नमः। ॐ सुखवागामृताब्दीन्धवे नमः। ॐ गोविन्दाय नमः। ॐ योगिनां पतये नमः। ॐ वत्सवातचराय नमः। ॐ अनन्ताय नमः। ॐ धेनुकासुरभञ्जनाय नमः। ॐ त्रिणीकृततृणावर्ताय नमः। ॐ यमलार्जुनभञ्जनाय नमः। ॐ उत्तालतालभेत्रे नमः। ॐ गोपगोपीश्वराय नमः। ॐ योगिने नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ इलापतये नमः। ॐ परं ज्योतिषे नमः। ॐ यादवेन्द्राय नमः। ॐ यदुद्वहाय नमः। ॐ वनमालिने नमः। ॐ पीतवासिने नमः। ॐ पारिजातापहारकाय नमः। ॐ गोवर्धनाचलोधर्त्रे नमः। ॐ गोपालाय नमः। ॐ सर्वपालकाय नमः। ॐ। अजाय नमः। ॐ निरञ्जनाय नमः। ॐ कामजनकाय नमः। ॐ कञ्जलोचनाय नमः। ॐ मधुघ्ने नमः। ॐ मधुरानाथाय नमः। ॐ द्वारकानायकाय नमः। ॐ बलिने नमः। ॐ वृन्दावनान्तसञ्चारिणे नमः। ॐ तुलसीदामभूषणाय नमः। ॐ शमन्तकमणिहर्त्रे नमः। ॐ नरनारायणात्मकाय नमः। ॐ कुब्जाकृष्णाम्बरधराय नमः। ॐ मायिने नमः। ॐ परमपुरुषाय नमः। ॐ मुष्टिकासूरचाणूरमल्लयुद्धविशारदाय नमः। ॐ संसारवैरिणे नमः। ॐ कंसारये नमः। ॐ मुरारये नमः। ॐ नरकान्तकाय नमः। ॐ अनादिब्रह्मचारिणे नमः। ॐ कृष्णाव्यसनकर्षकाय नमः। ॐ शिशुपालशिरश्छेत्रे नमः। ॐ दुर्योधनकुलान्तकाय नमः। ॐ विदुराक्रूरवरदाय नमः। ॐ विश्वरूपप्रदर्शकाय नमः। ॐ सत्यवाचे नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सत्यभामरताय नमः। ॐ जयिने नमः। ॐ सुभद्रापूर्वजाय नमः। ॐ जिष्णवे नमः। ॐ भीष्ममुक्तिप्रदायकाय नमः। ॐ जगद्गुरवे नमः। ॐ जगन्नाथाय नमः। ॐ वेणुनादविशारदाय नमः। ॐ वृषभासुरविध्वंसिने नमः। ॐ बाणासुरकरान्तकाय नमः। ॐ युधिष्ठिरप्रतिष्ठार्त्रे नमः। ॐ बर्हिबर्हावतंसकाय नमः। ॐ पार्थसारथिये नमः। ॐ अव्यक्ताय नमः। ॐ गीतामृतमहोदध्ये नमः। ॐ कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजाय नमः। ॐ दामोदराय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ दानवेन्द्रविनाशकाय नमः। ॐ नारायणाय नमः। ॐ परब्रह्मणे नमः। ॐ पन्नगाशनवाहनाय नमः। ॐ जलक्रीडासमाशक्तगोपीवस्त्रापहारकाय नमः। ॐ पुण्यश्लोकाय नमः। ॐ तीर्थपादाय नमः। ॐ वेदवेद्याय नमः। ॐ दयानिधये नमः। ॐ सर्वतीर्थात्मकाय नमः। ॐ सर्वग्रहरूपिणे नमः। ॐ परात्पराय नमः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।